विनाशन गणेश स्तोत्रम प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं पंचमं च षष्ठमं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशातु गजाननं द्वादशैतानि नमानि त्रिसन्ध्याय पटे नरः न च विघ्नाभयं तस्य सर्वसिद्धिकरं प्रभुं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणान् च लिखित्वा ये समर्पयेत् तस्य विद्याभये सर्वा गणेशस्य प्रसादिताम्। जय श्री संकट विनाशन स्तोत्रम संपूर्णम। जय बोलो गणेश महाराज की जय।